द्वितीयस्कन्धः अथ अष्टमोऽध्यायः 8th chapter राजोवाच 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 ब्रह्मणा चोदितो ब्रह्मन् गुणाख्याने गुणस्य च ब्रह्मणा चोदितो ब्रह्मन् गुणाख्याने गुणस्य च ब्रह्मणा चोदितो ब्रह्मन् गुणाख्याने गुणस्य च यस्मै यस्मै यथा प्राह नारदः देवदर्शनः यस्मै यस्मै यदा प्राह नारदः देवदर्शनः यस्मै यस्मै यदा प्राह नारदः देवदर्शनः ब्रह्मणा चोदितो ब्रह्मन् राजोवाच गुणाख्य राजोवाच ब्रह्मणा चोदितो ब्रह्मन् गुणाख्याने गुणस्य च यस्मै यस्मै यथा प्राग नारदः देवदर्शनः एतद्वेदितुमिच्छामि तत्त्वं वेदविदाम्बर हरेः अद्भुतवीर्यस्य कथालोकसुमङ्गलाः कथयस्व महाभाग यताहम् अखिलात्मनि कथयस्य महाभाग यताहम् अखिलात्मनि कथयस्य महाभाग यताहम् अखिलात्मनि कथयस्व कथयस्व महाभाग यताहम् अखिलात्मनि कथयस्व महाभाग यताहम् अखिलात्मनि कथयस्व महाभाग यताहम् अखिलात्मनि कृष्णे निवेश्य निस्सङ्गम् मनस्त्यक्ष्ये कलेवरम् कृष्णे निवेश्य निस्सङ्गम् मनस्त्यक्ष्ये कलेवरम् कृष्णे निवेश्य निस्सङ्गम् मनस्त्यक्ष्ये कलेवरम् कथयस्व महाभाग यताहम् अखिलात्मनि कृष्णे निवेश्य निस्सङ्गम् मनस्त्यक्ष्ये कलेवरम् शृण्वतः श्रद्धया नित्यम् गृणतश्च स्वचेष्टितम् कालेन नातिदीर्घेन भगवान् विशति हृदि प्रविष्टः कर्णरन्ध्रेण स्वानाभावसरोरुहम् प्रविष्टः कर्णरन्ध्रेण स्वानां भावसरोरुगौ प्रविष्टः कर्णरन्ध्रेण स्वानां भावसरोरुगौ दुनोति शमलं कृष्णः सलिलस्य यथा शरत् दुनोति शमलं कृष्णः सलिलस्य यथा शरौ यथा दुनोति शमल शरत् यथा शरते दुनोति शमलं कृष्णः सलिलस्य यथा शरदे दुनोति शमलं कृष्णः सलिलस्य यथा शरते प्रविष्टः कर्णरध्रेण स्वानां भावसरोरुगम् दुनोति शमलं कृष्णः
सलिलस्य यथा शरते धौतात्मा पुरुष कृष्णपादमूलं न मुञ्चति मुक्त सर्वपरिक्लेशः पान्तस्व शरणं यथा यदधातु मतो ब्रह्मन् देहारम्भोऽस्य धातुभिः यतधातु मदो ब्रह्मन् देगारम्भोऽस्य धातुभिः यदधातु मदो ब्रह्मन् देहारम्भोऽस्य धातुभिः यदृच्छया हेतुना वा भवन्तो जानते यथा यदृच्छया हेतुना वा भवन्तो जानते यथा यदृच्छया हेतुना वा भवन्तो जानते यथा यदुधातु मतो ब्रह्मन् देहारम्भोऽस्य धातुभिः यदृच्छया हेतुना वा भवन्तो जानते यथा आसीद्यदुदरात् पद्मम् लोकसंस्थानलक्षणम् यावानयं वै पुरुष यत्तावयवैः पृथक् तावानसौ इति प्रोक्तः संस्थावयववानिव अजसृजति भूतानि भूतात्मा यदनुग्रहात् अजसृजति भूतानि भूतात्मा यदनुग्रहादे अजसृजति भूतानि भूतात्मा यदनुग्रहादे तदृशे येन तद्रूपं नाभिपत्पसमुद्भवः तदृशे येन तद्रूपं नाभिपद्मसमुद्भवः तदृशे येन तद्रूपं नाभिपद्मसमुद्भवः अजसृजति भूतानि भूतात्मा यदनुग्रहादे तदृशे येन तद्रूपं नाभिपद्मसमुद्भवः स चापि यत्र पुरुषः विश्वस्थित्युद्भवाप्ययः मुक्त्वा आत्ममायां मायेशः शेते सर्वगुहाशयः पुरुषावयवैर्लोकाः सपालाः पूर्वकल्पिताः
पुरुषावयवैर्लोकाः सपालाः पूर्वकल्पिताः पुरुषावयवैर्लोकाः सपालाः पूर्वकल्पिताः लोकैरमुष्यावयवाः सपालैरिति शुश्रुम लोकैरमुष्यावयवाः सपालैरिति शुश्रुम लोकैरमुष्यावयवाः सपालैरिति शुश्रुम पुरुषावयवैर्लोकाः सपालाः पूर्वकल्पिताः लोकैरमुष्यावयवाः सपालैरिति शुश्रुम यावान् कल्पो विकल्पो वा यथा कालोऽनुमीयते भूतभव्यभवच्छब्द आयुर्मानं च यत्सतः कालस्य अनुगतिर्यातु लक्ष्यतेऽन्विबृहत्यपि कालस्यानुगतिर्यातु लक्ष्यतेऽन्विबृहत्यपि कालस्यानुगतिर्यातु लक्ष्यतेऽन्विबृहत्यपि यावत्यः कर्मगतयः यादृशीर्द्विजसत्तम यावत्यः कर्मगतयः यादृशीर्द्विजसत्तम यावत्यः कर्मगतयः यादृशीर्द्विजसत्तम कालस्यानुगतिर्यातु लक्ष्यतेऽन्विबृहत्यपि यावत्यः कर्मगतयः यादृशीर्द्विजसत्तम यस्मिन् कर्णसमावायः यथा येनोपगृह्यते गुणानां गुणिनां चैव परिणामम् अभीप्सताम् भूपातालककुव्योम ग्रहनक्षत्रभूभृताम् भूपातालक कुप्यो में ग्रगनक्षत्र भूभृदाम भूपातालक कुप्यो में ग्रगनक्षत्र भूभृदाम सरित्समुद्रद्वीपानां सम्भवश्चैतदोकसाम् परित्समुद्रद्वीपानां सम्भवश्चैददोकसाम् परित्समुद्रद्वीपानां सम्भवश्चैददोकसाम् भूपाताल कुप्योम मृगनक्षत्र भूभृदां परित्समुद्रद्वीपानां सम्भवश्चैददोकसाम् श्रीहरये नमः। श्रीहरये नमः श्रीहरये नमः गोपिका जीवन स्मरणं गोविंद गोविंद श्री प्रेमिकेन सद्गुरु महाराज की जय।